वेलकम टू ईपीजी पाठशाला। ईपीजी पाठशाला कृते सर्वेभ्यः सर्वाभ्यः स्वागतं सुस्वागतं च व्याहरामि। अद्य प्रथमपत्रस्य विषये चर्चा करिष्यते। विषय भवति लघुशब्देन्दुशेखरग्रन्थस्य परिभाषा प्रकरणम्। अत्र परनित्य अंतरंग अपवादानाम् उत्तरोत्तरं बलीयः इति एका परिभाषा वर्तते। असिद्धं बहिरंगमंतरंगे इति एका परिभाषा वर्तते। परिभाषा द्वयम् आधृत्य विचारः करिष्यते। अस्य पाठस्य मुख्यांशाः इत्थं भवन्ति। परिभाषार्थः पूर्वात् परं बलवत्, परात् नित्यं बलीयः, परात् अंतरंगं बलीयः, परात् अपवादो बलीयः, नित्यात् अंतरंगं बलीयः, अंतरंगात् अपवादो बलीयान् इति प्रथम परिभाषायाः विचार्य विषयः। असिद्धं बहिरंगमंतरंगे परिभाषायाः विचार्य विषयः भवति परिभाषार्थः अंतरंग पदार्थ निरूपणं, परिभाषायाः ज्ञापकम्, अस्याः न्यायमूलकत्वम् इति शंका, तस्याः समाधानम्। पाणिनिना सूत्राणि प्रणीतानि, तत्र उच्छर्गविधिः अपवादविधिः एवं प्रकारेण सूत्राणि विरचितानि। अष्टाध्याय्यां स्वविरचितानां सूत्राणां नियमनाय सूत्रेषु संदिग्धार्थत्ववारणाय केचन नियमाः प्रकल्पिताः पाणिनिना। तानि संदेहनिवर्तकानि नियमबोधकानि वाक्यानि परिभाषा सूत्राणि उच्यन्ते। परिभाषा सर्वशास्त्र उपकारिका प्रकाशिका वा, येन प्रकाशेन सूत्रस्य अर्थः स्पष्टी भवति। व्याकरण जगति परिभाषायाः द्वाभ्यां प्रकरणाभ्यां वर्णिताः सन्ति। यथा वाचनिकाः प्राइमरी, ज्ञापकसिद्धाः सेकेंडरी इति। पाणिनिना प्रतिपदोक्ता सूत्रात्मिका साक्षातुचरिता परिभाषा वाचनिकी। पाणिनीय सूत्र घटक पदार्थ द्वारा ज्ञाप्यमाना न्यायसिद्धा परिभाषा ज्ञापक परिभाषा इत्युच्यते। वाचनिकी परिभाषायाः उदाहरणं निर्दिश्यमानस्य आदेशाः भवन्ति। प्रथम विभागस्थाः परिभाषाः आलोचिताः, यं परिभाषा तु द्वितीय विभागस्था। अतएव नागेशेन परिभाषेन्दुशेखरे प्रोक्तं प्राचीन वैयाकरणतन्त्रे वाचनिकानि अत्र पाणिनीयतन्त्रे ज्ञापकन्यायसिद्धानि भाष्यवार्तिकयोः उपनिबद्धानि यानि परिभाषासूत्राणि तानि व्याख्यायन्ते इति। पाणिनीय व्याकरणे ज्ञापकन्यायाभ्यां प्रमाणितानि भाष्यवार्तिकयोः उपनिबद्धानि परिभाषारूपेण स्वीकृतानि। लोके शास्त्रे च प्रसिद्धा युक्तिः न्यायः। परिभाषेन्दुशेखरे सर्वा अपि व्याख्यायाः परिभाषाः ज्ञापक न्यायसिद्धाः एवेति स्वीकुर्वन्ति। एतासु परिभाषासु पर नित्य अंतरंग अपवादानाम् उत्तरोत्तरं बलीयः इति एषा परिभाषा अन्यतमा वर्तते। यं परिभाषा शास्त्रस्य बलवत्व प्रयोजिका भवति। परनित्य अंतरंग अपवादानाम् उत्तरोत्तरं बलीयः।
इति या परिभाषा वर्तते तस्याः परिभाषायाः अर्थः विवेच्यते। परनित्य अंतरंग अपवाद शास्त्राणां मध्ये पूर्व अपेक्षया उत्तरोत्तरं शास्त्रं बलवत्तरम् इति परिभाषायाः अर्थः। उत्तरोत्तरम् इत्यत्र आनुपूर्वे द्वे वाच्ये इति द्वित्वम्। आनुपूर्वी नाम क्रमः, पौर्वापर्यम् इति वा। क्रमगम्यमाने विवक्षिते पदस्य द्वित्वं भवति। बलवत् शब्दात् द्विवचन विभज्य उपपदे तरवीययस्सुन् इति सूत्रेण द्विवचने यस्सुन् प्रत्यये बिन्मतोः लुक् इति सूत्रेण मतु प्रत्ययस्य लुकि बलीय इति रूपं निष्पन्नम्। अत्र द्विवचने एव यस्मिन् प्रत्यय विधानात् पूर्वपरयोः परं बलीयः इत्यत्र तत्संबंधः संगठते। परन्तु पूर्व पर नित्य अंतरंगेषु अंतरंगं बलीयः इति अन्वयो न भवति। तत्र बहुषु प्रकर्षत्वबोधाय अतिशायने तमब इष्टनौ इति इष्टन् प्रत्ययो विधीयते। अतः पूर्वपरयोः परं बलीयः इति प्राथम्येन उच्यते। ततः अन्यत्र बलिष्ठम् इति संयोजनीयम्। लोकेपि यस्मिन् प्रत्ययोः प्रयोगसाङ्कर्यं दृश्यते। यस्मिन् प्रत्ययस्य स्थाने इष्ठन् प्रत्ययस्य व्यवहारः, इष्ठन् प्रत्ययस्य स्थाने यस्मिन् प्रत्ययस्य व्यवहारो लोके दृश्यते। कस्यचित् पुत्रद्वयेपि प्रथमस्य कृते ज्येष्ठशब्दस्य व्यवहारो अवलोक्यते। अथवा पूर्वपरयोः परं बलीयः, पूर्वनित्ययोः नित्यं बलीयः, परनित्ययोः नित्यं बलीयः, एवं प्रकारेण अन्वयः करणीयः। तत्र आदौ आगच्छति पूर्वात् परं बलवत् भवति। विप्रतिषेधे परं कार्यम् इति पाणिनिसूत्रं पूर्वात् परं बलवत् इत्यत्र बीजम्। अनेन सूत्रेण पूर्वशास्त्रस्य अपेक्षया परशास्त्रस्य बलवत्वं प्रतिपाद्यते। यत्र तुल्यबलविरोधः भवति तत्र परं कार्यं स्यात् इति पाणिनिना निर्देशः कृतः। उदाहरणं यथा वृक्षेभ्यः इति। वृक्षशब्दात् भ्यस् प्रत्यये सुपि च इत्यनेन सूत्रेण दीर्घं प्राप्नोति। बहुवचने झल्येति इति सूत्रेण एत्वं प्राप्नोति। तर्हि अत्र दीर्घं कर्तव्यम् अथवा एत्वम्। एत्वदीर्घयोः युगपत् प्रवृतौ स्वस्वनिमित्तस्य आन्तर्यं न संभवति। अतएव तुल्यविरोधत्वात् विप्रतिषेधे परं कार्यम् इति सूत्रेण परत्वात् दीर्घं बाधित्वा एत्वं भवति। ततः परात् नित्यं बलीयः इत्यस्मिन् विषये विचारः क्रियते। परशास्त्र अपेक्षया नित्यशास्त्रं बलवत् भवति।
अतः परशास्त्रस्य नित्यशास्त्रस्य च यदा युगपत् प्रवृत्तिर्भवति तदा नित्यशास्त्रस्य एव प्रवृत्तिः स्यात्। किं तावत् नित्यत्वम् इति जिज्ञासायां पतञ्जलिना नित्यलक्षणं भाष्ये प्रदर्शितम्। कृताकृतप्रसङ्गित्वं नित्यत्वं कृतेऽपि यत् प्राप्नोति अकृतेऽपि यत् प्राप्नोति तन्नित्यम्। तथा च नित्यस्य सदा प्राप्तत्वेन अन्यशास्त्रस्य कृतेस्मिन् अप्राप्तत्वेन तद अभावः पक्षे निश्चितो वर्तते। अनिश्चितभावकस्य सूत्रस्य अप्रवृत्तिकल्पनापेक्षया निश्चिताभावकस्य अप्रवृत्तिरेव समीचीना भवति। एकस्य भावः कृते अकृते क्वापि न क्लुप्तः, अन्यस च कृते पक्षे अभावः निश्चितः। अतः यस्य भावः कदाचित् भवेत् तस्यैव भावः सर्वदा कल्पनीयः इति नित्यशास्त्रस्य बलवत्वे बीजम्। अस्य उदाहरणं भवति तुदति। तुदधातोः तिप्रत्यये पुगन्तलघुपदस्य च इति सूत्रेण गुणः प्राप्नोति। एवं च तुदादिभ्यः शः इति सूत्रेण शप्रत्ययश्च प्राप्तः। तत्र गुणे कृतेपि सप्रत्ययः प्राप्नोति अकृतेपि। अतः तस्य नित्यत्वम्। सप्रत्यये कृते गुणो न प्राप्नोति यतोहि सप्रत्यये कृते शकारस्य इत्संज्ञायां सित्वात् अपित् सार्वधातुकत्वेन ङित्वत् भावेन किङिति च इति सूत्रेण गुणो निषिध्यते। परातन्तरङ्गं बलीयः इत्यस्य उदाहरणं किं किं तावत् बीजम् इत्यस्मिन् विषये चर्चा क्रियते। परशास्त्र अपेक्षया अंतरंगशास्त्रं बलवत् भवति। बहिरंगशास्त्रीय निमित्त समुदाय मध्ये अंतर्भूतानि अंगानि निमित्तानि यस्य तद अंतरंगं भवति। परातंतरंगस्य बलवत्वे उदाहरणं भवति उभये देवमनुष्याः। अत्र प्रथम चरम तयाल्प अर्ध कतिपय नेमाश्च इति सूत्रेण विकल्पेन सर्वनाम संज्ञा प्राप्नोति। सर्वादीनि सर्वनामानि इति सूत्रेण नित्या सर्वनाम संज्ञा प्राप्ता। प्रथम चरम इति सूत्रं परं भवति। सर्वादीनि सर्वनामानि इति सूत्रं अंतरंगं भवति। यतोहि विकल्पेन विहित सर्वनाम संज्ञायाः यस्पर्यन्तं निमित्तम् अस्ति। नित्य संज्ञायास्तु उभय शब्दमात्रं निमित्तम्। अतः नित्य सर्वनाम संज्ञा अंतर्भूत निमित्तत्वेन अंतरंगा भवति। अतः परमपि विकल्पं सर्वनाम संज्ञां बाधित्वा नित्या सर्वनाम संज्ञा भवति। परात् अपवादो बलीयान्। परशास्त्रापेक्षया अपवादशास्त्रस्य बलवत्वं प्रतिपादितम्। अत्र कः अपवाद पदार्थः इति जिज्ञासायां येन न प्राप्ते यो विधिः आरभ्यते स तस्य बाधको भवति इति परिभाषा परिभाषेन्दुशेखरे प्रदर्शिता।
अर्थात यत्कर्तृक अवश्य प्राप्तौ यो विधि आरभ्यते स विधि तस्य अवश्य प्राप्तस्य विधेः बाधको भवति। अथवा निरवकाशो विधिः अपवादः। सामान्येन कार्यविधायकः उच्छर्गः विशेषेण च कार्यविधायको अपवादः। परातपवादो बलीयान् इत्यस्य उदाहरणं दध्ना दधि टा इत्यत्र अस्थि दधि सस्थि अक्ष्णाम् अनङ्गुदात्तः इति सूत्रेण अनङ्गादेशः प्राप्तः। अत्र ङिच्च इति परिभाषया अन्त्यस्य स्थाने अनङ्गादेशः प्राप्तः। अनेकाल्सित् सर्वस्य इति परिभाषया अनेकालत्वात् संपूर्णस्य स्थाने अनङ्गादेशः प्राप्नोति। अनेकाल सूत्रं यद्यपि परं तथापि तं बाधित्वा ङिच्च इति अपवादत्वात् अन्त्यस्य स्थाने अनङ्गादेशो विधीयते न तु संपूर्णस्य स्थाने। नित्यातन्तरङ्गं बलीयः इत्यस्मिन् विविच्यते। नित्यातन्तरङ्गं बलीयः इति बोध्यते। असिद्धं बहिरङ्गमन्तरङ्गे इति परिभाषा तत् बलवत्वं प्रतिपादयति। नित्यातन्तरङ्गस्य बलवत्वे उदाहरणं भवति ग्रामणिनी कुले। अत्र ग्रामणी इति अवस्थायाम् इको अचि विभक्तौ इति सूत्रेण नुं प्राप्नोति। एवं च ह्रस्व नपुंसके प्रातिपदिकस्य इति सूत्रेण ह्रस्वः प्राप्नोति। ह्रस्वे कृते अकृते च नुं प्राप्नोति। अतः नुं भवति नित्यं। नुं शास्त्रीय निमित्त अंतर्भूत निमित्तकत्वात् ह्रस्वः अंतरंगः। अतः अंतरंगत्वात् ह्रस्वः नुमं बाधित्वा प्रवर्तते। ततः नित्यत्वात् नुं विधीयते। आदौ नुमि कृते तु अजन्तत्वाभावात् ह्रस्वत्वं न प्राप्नोति। अंतरंगात् अपवादो बलियान् भवति। किप्तावत् अंतरंगम अल्पापेक्षम अंतरंगम पूर्व उपस्थिति निमित्तकम अंतरंगम धातु उपसर्गयोः कार्यम अंतरंगम इति अंतरंगस्य बहुनि लक्षणानि प्रदत्तानि नागेशेन। निरवकाशो विधिः अपवादः। अंतरंगात् अपवादस्य बलवत्वे उदाहरणं भवति दैत्यारिः। दैत्य युक्त अरिः इति स्थिते अकस्सवर्णे दीर्घ इति सूत्रेण दीर्घ प्राप्नोति। आद्गुणः इति सूत्रेण गुणोऽपि प्राप्तः। दीर्घकार्यं भवति परं गुणकार्यं भवति अंतरंगम। अंतरंगत्वात् गुणः स्यात् परन्तु दीर्घ भवति अपवादः। अपवादत्वात् गुणं बाधित्वा सवर्ण दीर्घो विधीयते। अतएव दैत्यारिः इति रूपं निष्पन्नं भवति। इत्थं परनित्य अंतरंग अपवादानाम् उत्तरोत्तरं बलीयः इति परिभाषा विषये व्याख्यानं संजातम्। अधुना निष्कर्षः उपस्थाप्यते। पर नित्य अंतरंग अपवादानाम् उत्तरोत्तरं बलीयः इति सूत्र विश्लेषण विशेष साधिता परिभाषा। उत्तरोत्तरम इत्यत्र
पौर्वापर्यगम्यमानस्य विवक्षितत्वात् द्वित्वं भवति। कर्मधारयवत् उत्तरेषु इति सूत्रेण विभक्तेः लुक् भवति। परनित्य अन्तरङ्गोपवादानाम् इति यतश्च निर्धारणम् इति सूत्रेण निर्धारणे षष्ठी भवति। परं च नित्यं च अन्तरङ्गं च अपवादश्च इति विग्रहे इतरेतरयोगद्वन्द्वसमासः। बलीयः इत्यत्र बलवत् शब्दात् यशुन् प्रत्ययः। पूर्वात् परं बलवत् इत्यस्य उदाहरणं वृक्षेभ्यः विप्रतिषेधे परं कार्यम् इति सूत्रं पूर्वात् परं बलवत् इत्यस्य बीजं कृताकृत प्रसंगे नित्यं परात् नित्यं बलीयः इत्यस्य उदाहरणं तुदति। बहिरंग शास्त्रीय निमित्त समुदाय मध्ये अंतर्भूतानि अंतरंगानि निमित्तानि यस्य तत् अंतरंगम। परात् अंतरंगस्य बलवत्वे उदाहरणम् उभये देव मनुष्याः। निरवकाशो विधिः अपवादः। परात् अपवादस्य बलवत्वे उदाहरणं दध्ना। नित्यात् अंतरंगस्य बलवत्वे उदाहरणं ग्रामनिनीकुरे। अंतरंगात् अपवादस्य बलवत्वे उदाहरणं दैत्यारिः। अधुना असिद्धं बहिरंगमंतरंगे इति परिभाषा विषये विचारः करिष्यते। परिभाषायाः आश्रयणेन इष्टसाधनं भवति। अतः इष्टसिद्ध्यर्थं याः परिभाषाः वैयाकरणैः स्वीकृताः तासां परिभाषाणां वर्गीकरणं कृतं व्याख्याकारैः। अष्टाध्यायी ग्रंथे यानि परिभाषासूत्राणि पाणिनिना विरचितानि तानि सूत्ररूपाः परिभाषाः इत्युच्यन्ते। अनेकानि वाक्यानि वार्तिककारेण पठितानि। तानि वाक्यानि परिभाषा सदृशानि सन्ति। अतः वार्तिकरूपाः परिभाषाः इति कथ्यन्ते। महाभाष्यकारेण वचनरूपेण परिभाषाः पठिताः। भाष्यकारस्य एतादृशं वचनम् उत्तरकाले परिभाषाकारैः परिभाषात्वेन अंगीक्रियते। परिभाषेन्दुशेखरे परिभाषायाः विभागत्रयं नागेशेन प्रदर्शितं। तयथा ज्ञापकसिद्धा परिभाषा, न्यायसिद्धा परिभाषा, वाचनिकी परिभाषा। का नाम ज्ञापकसिद्धा परिभाषा? यं परिभाषा मुख्यतः द्विविधा भवति। निर्देशानुपपत्ति ज्ञापक ज्ञापिता, अर्थानुपपत्ति ज्ञापक ज्ञापिता च। सूत्रस्य सूत्रांशस्य वा प्रतिपादितो अर्थः येन विना अनुपपन्नं भवति तदेव तस्य ज्ञापकम्। ज्ञापक ज्ञापितार्थेन तस्यार्थस्य संगतेर्भवति। कानिचित् सूत्राणि परिभाषां विना व्यर्थानि इति प्रतीयन्ते। सूत्रं व्यर्थीभूय, सिद्धप्रयोगं व्यर्थीभूय, सूत्रोपात्तं पदं व्यर्थीभूय इमानि वचनानि उपायत्रयेण ज्ञापितानि। ज्ञापकस्य यत् लक्षणं भवति यत् स्वांशे चारितार्थ्यं वचनसिद्धिः फलं चान्यत्र। तदनन्तरं न्यायसिद्धा परिभाषा। न्यायशब्देन परिभाषा विषये लोकन्यायः इत्यर्थः निष्पद्यते। लोके शास्त्रे च प्रसिद्धवचनं न्यायः इति कथ्यते।
यथा छिन्न पुच्छ विशिष्टः श्वा स्वापदेन व्यवह्रियते न तु अस्वादिपदेन। अतः एकदेश विकृतम् अनन्यवत् इति लोकन्याय सिद्धा परिभाषा वर्तते। वाचनी की परिभाषा। याः परिभाषाः पाणिनि कात्यायन पतंजलिभिः साक्षात् कंठरवेण वचन रूपेण प्रतिपादिताः ताः भवन्ति वाचनिकी परिभाषा। वचनेन प्रोक्ता वाचनिकी। वचनतया या परिभाषा मुख्य व्याख्यान संदर्भे सूत्र व्याख्यान संदर्भे पठिता प्रतिपन्ना च विद्यते सा वाचनिकी परिभाषा। एवं विधेषु परिभाषायाः वर्गीकरणेषु असिद्धं बहिरंगमंतरंगे परिभाषायाः कुत्र अंतर्भावो वा भवति इति मनसि जिज्ञासा उदेति। असिद्धं बहिरंगमंतरंगे परिभाषायाः अर्थः विविच्यते। असिद्धं बहिरंगमंतरंगे इत्यत्र अंतः शब्दः मध्यवाची, अंग शब्दः निमित्तपरः। अत्र शरीर अवयववाची अंग शब्दो न गृह्यते, अथवा अंग संज्ञापरः न अंग शब्दः। व्याकरणे शब्दस्य प्राधान्यात् शब्द एव निमित्ततया गृह्यते। अतः अंतः मध्ये बहिरंग शास्त्रीय निमित्त समुदाय मध्ये अंतर्भूत अंगानि निमित्तानि यस्य तद अंतरंगम। तदीय निमित्त समुदायात् बहिर्भूतांगकं बहिरंगम। तथा च अंतरंग कार्ये कर्तव्ये बहिरंग शास्त्रम असिद्धम इति अस्याः परिभाषायाः अर्थः निष्पन्नः। अंतरंग पदस्य कः अर्थः इति जिज्ञासा आगच्छति। अतएव अंतरंग पदार्थः अधुना निरूप्यते। अंतरंगत्वम् अनेक विधं भवति। अंतर्भूत निमित्तकत्वम् अंतरंगत्वम्, शीघ्र उपस्थिति निमित्तकत्वम् अंतरंगत्वम्, अपर निमित्तकत्वम् अंतरंगत्वम्, अल्पापेक्षत्वम् अंतरंगत्वम्। बहिरंगत्वं तु अंतरंगत्वेन अभीप्सित शास्त्रे अंतरंगत्व प्रयोजक यो धर्मः दृष्टः तद अभाववत्व रूपम् अत्र अर्थकृत बहिरंगत्वस्य अनाश्रयणं दृश्यते। व्याकरणं शब्दशास्त्रं वर्तते। अस्य शब्दस्य प्राधान्यम्। अतः अंग शब्देन शब्दरूपम् एव निमित्तं गृह्यते। एवं च अर्थनिमित्तकस्य बहिरंगत्वं स्वीक्रियते। अर्थनिमित्तकस्य बहिरंगस्य अनाश्रयणातेव न तिस्रो चतस्रो इति निषेधः चरितार्थः। त्रिशब्दस्य स्त्रीलिंगे षष्ठी विभक्ति बहुवचने त्रियुक्त आम् इति स्थितौ परत्वात् त्रयादेशं बाधित्वा तिस्रादेशो भवति। एवं च सकृतगतौ विप्रतिषेधे यत् बाधितं तत् बाधितम् एव इति परिभाषया
पुनः त्रयादेशो न भवति। तथा च नामी इति सूत्रेण प्राप्तस्य दीर्घस्य निषेधाय न तिस्रु चतस्रु इति सूत्रं कृतं पाणिनिना। यदि अर्थकृतं बहिरंगम आश्रियेत तर्हि तिस्रादेशे स्त्रीत्व रूपस्य अर्थस्य अपेक्षितत्वात् तिस्रादेशो बहिरंगो भवति। अतः तिस्रादेशम असिद्धम विधाय अंतरंगत्वात् त्रयादेशो प्राप्तः। तेन नामी परे तिस्रु शब्दस्य अभावात् दीर्घ निषेधाय प्रणीतम न तिस्रु चतस्रु इति सूत्रम व्यर्थम स्यात्। अस्याः परिभाषायाः लिंगम निरूप्यते। अधुना अंतरंग शास्त्रत्वम अस्याः परिभाषायाः लिंगम अर्थात अस्याः परिभाषायाः उपस्थित प्रयोजकं चिह्नम अंतरंग शास्त्रमस्ति। अंतरंग शास्त्रं दृष्ट्वा यम परिभाषा प्रवर्तते तत्र गत्वा च यम प्रतिपादयति यत् बहिरंग शास्त्रं नास्ति इति। अस्य फलं भवति त्रिपाद्याम् अंतरंग परिभाषायाः अप्रवृत्ति। त्रिपाद्याम् अंतरंग शास्त्रस्य असिद्धत्वात् उपस्थिति प्रयोजकस्य चिह्नस्य अभावेन अंतरंग परिभाषा न प्रवर्तते। बहिरंग शास्त्रं तु अंतरंग परिभाषायाः न लिंगम परिभाषायाः ज्ञापकत्वं निरूप्यते। असिद्धम बहिरंगम अंतरंगे इति परिभाषा ज्ञापक सिद्धा परिभाषा। बाह ऊठ सूत्रस्थम ऊठ ग्रहणम अस्याः ज्ञापकम। विश्वौह इत्यत्र उठीकृते एत्ये धत्युठसु इत्यनेन सूत्रेण वृद्धि विधीयते। अर्थात बाह ऊठ सूत्रे ऊठ विधानम वृद्धि विधानार्थम। बाह ऊठ सूत्रे ऊठ ग्रहणम न कर्तव्यम। संप्रसारण पदम अनुवर्त्य वाह संप्रसारणम विधीयताम। विश्ववाह युक्त असिति स्थिते वकारस्य संप्रसारणे उकारे जाते संप्रसारणाच्च इति पूर्वरूपे विश्व ऊह अस इति स्थिते पुगंत लघुपदस्य च इति गुणे ओकारे विश्व ओह अस इत्यत्र वृद्धिरेचि इति सूत्रेण वृद्धौ विश्वौह इति रूपम सिद्धम भवति। अतः बाहूठ इति सूत्रे ऊठ ग्रहणम व्यर्थम भवति। तत् व्यर्थम सत् अंतरंग परिभाषां ज्ञापयति। ज्ञापितायां परिभाषायां तु ऊठ ग्रहणम चरितार्थम सस्पर्यन्तम अपेक्ष्य प्रवृत्तत्वात् बाह इति सूत्रेण विहितं संप्रसारणं बहिरंगम। लघुपद गुणाः अंतरंग। अतः लघुपद गुणस्य दृष्ट्या संप्रसारणस्य असिद्धत्वात् गुणः न स्यात्। तस्मात् विश्वयुक्त ऊह इत्यत्र गुणे विश्वौह इति रूपं स्यात्। इष्यते च विश्वौह इति रूपं न गुणः इष्यते तत्र वृद्धि। अतः ऊठ विधानं चरितार्थम। ऊठ कृते तु एत्ये धतुष्ठसु इति सूत्रेण वृद्ध्या विश्वौह इति रूपं सिद्धम्। अस्याः
ज्ञापकत्वम् अस्माभिः प्रतिपादितम्। अस्याः न्यायमूलकत्वम् इति शंका अपि वर्तते। लोकः प्रत्यङ्वर्ती दृश्यते, अर्थात् अंतरंगे मनुष्यः प्रवृत्तिशीलो भवति। मनुष्यः प्रातः उत्थाय प्रथमं शरीरकार्याणि करोति, ततः सुहृदां कार्यं करोति, ततः सम्बन्धिनाम्। अनेन लौकिकदृष्टान्तेन बहिरंगापेक्षया अंतरंगस्य प्राथम्येन प्रवृत्तिः सिद्धा। अंतरंग परिभाषायाः न्यायमूलकत्वम् अचः परस्मिन् सूत्रे भाष्ये उक्तम्। न्यायसिद्धे अर्थज्ञापकानुसरणं न समीचीनम् इति शंका उदेति। अस्याः समाधानं नागेशेन विहितम्। अंतरंगे कर्तव्ये जातस्य बहिरंगस्य तत्काल प्राप्तस्य च बहिरंगस्य असिद्धत्वम् अनया परिभाषया बाध्यते। अस्याः न्यायमूलकत्वे पूर्वमेव जातस्य बहिरंगस्य पश्चात् प्रवृत्तेन अंतरंगशास्त्रेण असिद्धत्वम् लोकन्यायेन प्रतिपादयितुं न शक्यते। अंतरंग बहिरंग कार्योः युगपत् प्राप्तौ बहिरंग कार्य अपेक्षया अंतरंग कार्यं पूर्वं करोति इत्येव लोकदृष्टान्तम्। न तु कृतम् अपि बहिरंगम अकृतम् इव मन्यते। अर्थात जात बहिरंग असिद्धत्वम् समकाल प्राप्त बहिरंगस्य सिद्धत्वम् इति उभयविधः परिभाषायाः विषयः लोकन्यायेन युगपत् प्राप्त विषयता न स्यात्। अतः उभयविध प्रमाण उपन्यासार्थं ज्ञापक प्रदर्शनम् आवश्यकम्। अतएव इयं ज्ञापक सिद्धा परिभाषा इति सिद्धान्तः। पुनरपि शंका गच्छति यत् अंतरंग परिभाषा ज्ञापितेपि उठग्रहणं व्यर्थम् इति। किमर्थम् इति चेत् नाजानन्तर्ये वहिष्ठ्व प्रक्लुप्तिः इति एका परिभाषा वर्तते। अनया परिभाषया अजनिष्टं जतान्तर्यं तन्निमित्तके विधौ अंतरंगे शास्त्रे कर्तव्ये बहिरंग परिभाषायाः प्रवृत्तिः स्यात्। अर्थात अचः अन्य आनंतर्य निमित्तके अंतरंगे कर्तव्ये जातस्य बहिरंगस्य असिद्धत्वं न भवति। अनया परिभाषया अन्य आनंतर्य अनिमित्तके अजनिष्टे लघुपद गुणे कर्तव्ये बहिरंग परिभाषायाः प्रवृत्तौ गुणे वृद्धौ रूपसिद्ध्या बाह ऊठु इति सूत्रे ऊठग्रहणं व्यर्थम् इति पुनरपि शंका उत्थापिता। अस्यायाः शंकायाः समाधानं नागेशेन कृतम्। वस्तुतः नाजानन्तर्ये वशिष्ठ प्रक्लुप्तिः इति परिभाषा न स्वीक्रियते। अंतरंग परिभाषायाः अनित्यत्व ज्ञापनेन एव सर्वं कार्यं सिद्ध्यति। अतः नाजानन्तर्ये परिभाषायाः कोऽपि उपयोगः नास्ति। लक्ष्यानुरोधात् अंतरंग परिभाषायाः प्रवृत्तिः अप्रवृत्तिश्च कल्प्यते।
नाजानन्तर्य परिभाषायाः स्वीकारे अयजे इन्द्रमिति वाक्य संस्कार पक्षे दोषः प्रदर्शितः नागेशेन। यज धातोः लङ् लकारे उत्तम पुरुष एकवचने इट् प्रत्यय अडागमे सब विकरणे च अयज इ इन्द्रम इत्यत्र वाक्य संस्कार पक्षे आद्गुणः इति सूत्रेण गुणः प्राप्तः। इंद्र घटक इकारेण सह द्वयोः इकारयोः दीर्घः प्राप्तः। पदद्वय संबंधी वर्णद्वय निमित्तकत्वात् दीर्घस्य बहिरंगत्वात् असिद्धत्वेन गुणे कृते उक्तम रूपम सिद्ध्यति। नाजानन्तर्ये परिभाषायाः सत्त्वे तु अंतरंग परिभाषायाः अप्रवृत्तौ अयजे इन्द्रम इत्यत्र दोषः स्यात्। अतएव अंतरंग परिभाषायाः अनित्यत्व कल्पने इष्टानुरोधात् व्यवस्था करणीया। इत्थम असिद्धम बहिरंगम अंतरंगे इति परिभाषायाः व्याख्यानं संपन्नम्। अधुना अस्य पाठस्य निष्कर्षः उत्थाप्यते। असिद्धम बहिरंगम अंतरंगे इति ज्ञापक सिद्धा परिभाषा। बाह ऊठ इति सूत्रे ऊठ ग्रहणम अस्याः ज्ञापकम्। भाष्यकार मते यम न्याय सिद्धा परिभाषा। अंतरंग शब्दे अंतः शब्दः मध्यवाच्य, अंग शब्दः निमित्तपरः। अर्थ निमित्तं बहिरंगम अत्र न स्वीक्रियते। अंतरंग शास्त्रम अस्याः परिभाषायाः लिंगम। अंतरंगे कर्तव्ये जातस्य बहिरंगस्य समकाल प्राप्तस्य च बहिरंगस्य असिद्धत्वम् अनया परिभाषया बाध्यते। नाजानन्तर्ये परिभाषा नागेशेन न स्वीकृता। असिद्धम बहिरंगम अंतरंगे इति परिभाषा अनित्या। अंतरंग परिभाषायाः अनित्यत्व कल्पने इष्टानुरोधात् व्यवस्था करणीया। व्याख्यानं संपन्नम्।